अथ तंत्रोक्तं देवी सूक्तं नमो देव्यै महादेव्यै शिवायै सत्तं नमः नमः प्रकृते भद्राय नेता प्रणता स्मतां रौद्राय नमो नित्याय गौर्यै धात्राय नमो नमः ज्योत्स्नाय चिन्दरूपिणे सुखाय सत्तं नमः कल्याणे प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः नैऋत्ये भूव्रतां लक्ष्मी शर्वाणे ते नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारिण्ये ख्यातयो तथैव कृष्णाय धूम्राय सततं नमः अतिसौम्यातिरौद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाय देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्यमेभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां च अखिलेश या भूतेषु सत्तं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृत्सन्मे तद्व्याप्त जगत् नमस्तस्यै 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 नमो नमः यस्तु सुरे पूर्वभिः संशया तथा सुनंदने सेविता करतु सानुशुभेतीश्वरी शुभानि भद्राणि भयन्तु चापद या साम्प्रतं चौदत्यपितैरस्माभिरीशा सचुन्मस्यते या सस्मता दक्षमहन्ति न सर्वापद्यो भक्तिविनम्रमूर्तिभिः। जय जगदम्बे।